गणनाथ सरस्वती रविशुक्र बृहस्पतीन् पञ्चैतान् संस्मरे नित्यं वेदवाणीं प्रवर्तयेत् अजास्य पीतवर्णः स्यात् यजुर्वेदोक्तसूत्रधृक् वामे कुलिशपाणिस्तु भूतिदो मङ्गलप्रदः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। हरिः ॐ भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अधीनो ब्रूहिषु मनसीयमानो वायगुष्याम पराणुदानः सपतनान्नः खोडाशिस्तोमः सहसा जातान् प्राणुदानः सपतनान् प्रत्यजातान् जातवेदोऽनुदशवा अधीनो ब्रूहिषु मनसीयमानो वायगुष्याम पराणुदानः सपतनान्नः
दशवा आधीनो ब्रूहि सुमानसि यामानो वायगुजियाम पराणुदानः सपतनान्ना षोडशीस्तोम ओजो द्राविडाञ्चतुश्चत्वारिगुंशस्तोमो वर्चो द्राविडाम् अग्नेः पुरीखामसि अप्सो नामतान्त्वा विषवे अभिगृह्णन्तु देवा स्तोमा पृष्ठा घृतवती हसीदपराजा वदसमे द्रविडायाजसव एव छन्दः षोडशीस्तोम ओजो द्रविडाञ्चतुश्चत्वारिगुंशस्तोम वर्चो द्रविडाम् अग्नेः पुरीखामसि अप्सो नामतान्त्वा विषवे अभिगृह्णन्तु देवाः स्तोमा पृष्ठा घृतवती हसीदपराजा वदसमे द्रविडायाजसव एव छन्दः लवन् षोडशीस्तोम ओजो द्राविडाञ्चतुश्चत्वारिगुंशस्तोमो वर्चो द्राविडाम् अग्नेः पुरीखामसि अप्सो नामतान्त्वा विषवे अभिगृह्णन्तु देवाः स्तोमा पृष्ठा हसीदपराजा वदसमे द्रविडायाजसव एव छन्दः लवन् षोडशीस्तोम ओजो द्रविडाञ्चतुश्चत्वारिगुंशस्तोमो वर्चो द्रविडाम् अग्नेः पुरीखामसि अप्सो नामतान्त्वा विषवे अभिगृह्णन्तु देवाः स्तोमा पृष्ठा घृतवती हसीदपराजा वदसमे द्रविडायाजसव एव छन्दः देवरे बाट एव छन्दः षोडशीस्तोम ओजो द्रविडाञ्चतुश्चत्वारिगुंशस्तोमो वर्चो द्रविडाम् अग्नेः पुरीखामसि अप्सो नामतान्त्वा विषवे अभिगृह्णन्तु देवाः स्तोमा पृष्ठा घृतवती हसीदपराजा वदसमे द्रविडायाजसव एव छन्दः षोडशीस्तोम ओजो द्रविडाञ्चतुश्चत्वारिगुंशस्तोमो वर्चो द्रविडाम् अग्नेः पुरीखामसि अप्सो नामतान्त्वा विषवे अभिगृह्णन्तु देवाः स्तोमा पृष्ठा घृतवती हसीदपराजा वदसमे द्रविडायाजसव एव छन्दः षोडशीस्तोम ओजो द्रविडाञ्चतुश्चत्वारिगुंशस्तोमो वर्चो द्रविडाम् अग्नेः
खामसि अप्सो न मतान् त्वा विशवे अभिगृह्णन्तु देवाः स्तोमा पृष्ठा घृतवती हसीदपराजा वादसमे द्रविणायजसव एव छन्दः होडाशी स्तोम ओजो द्रविणं चतुश्चत्वारिग्नो षस्तोमो वर्चो द्रविणम् अगनेः पुरी खामसि अप्सो न मतान् त्वा विशवे अभिगृह्णन्तु देवाः स्तोम पृष्ठा घृतवती हसीदपराजा वादसमे द्रविणा यजसव एव छन्दः होडाशी स्तोम ओजो द्रविणं चतुश्चत्वारिग्नो षस्तोमो वर्चो द्रविणम् अगनेः पुरी खामसि अप्सो न मतान् त्वा विशवे अभिगृह्णन्तु देवाः स्तोम पृष्ठा घृतवती हसीदपराजा वादसमे द्रविणायजसव एव छन्दः होडाशी स्तोम ओजो द्रविणं चतुश्चत्वारिग्नो षस्तोमो वर्चो द्रविणम् अगनेः पुरी खामसि अप्सो न मतान् त्वा विशवे अभिगृह्णन्तु देवाः स्तोम पृष्ठा घृतवती हसीदपराजा वादसमे द्रविणायजसव एव छन्दः होडाशी स्तोम ओजो द्रविणं चतुश्चत्वारिग्नो षस्तोमो वर्चो द्रविणम् अगनेः पुरी खामसि अप्सो न मतान् त्वा विशवे अभिगृह्णन्तु देवाः स्तोम पृष्ठा घृतवती हसीदपराजा वादसमे द्रविणा यजसव एव छन्दो वारेव छन्दः शम्भुश्छन्दः परिभुश्छन्द आच्छन्दो मानसछन्दो व्याचसछन्दः सिन्धुषछन्दः समुद्रश्छन्दः शरीरञ्छन्दः काकुपछन्दस्त्रिकाकुपछन्दः काव्यञ्छन्दो अङ्कुपञ्छन्दोऽक्षरपङ्क्तिश्छन्दः पदपङ्क्तिश्छन्दो विष्टारपङ्क्तिश्छन्दः क्षूरो भ्राजसछन्द आच्छन्दः प्रच्छन्दः एव छन्दो वरिव छन्दः शम्भुश्छन्दः परिभुश्छन्द आच्छन्दो मानसछन्दो व्याचसछन्दः सिन्धुषछन्दः समुद्रषछन्दः शरीरञ्छन्दः काकुपछन्दस्त्रिकाकुपछन्दः काव्यञ्छन्दो अङ्कुपञ्छन्दोऽक्षरपङ्क्तिश्छन्दः पदपङ्क्तिश्छन्दो विष्टारपङ्क्तिश्छन्दः क्षूरो भ्राजसछन्द आच्छन्दः प्रच्छन्दः लवन एव छन्दो वरिव छन्दः शम्भुश्छन्दः
सुबुद्धीर शम्भुश्छन्दः परिभुश्छन्दः छन्दो मानसछन्दो व्याचसछन्दः सिन्धुषछन्दः समुद्रसछन्दः शरीरच्छन्दः ककुपछन्दः काव्यच्छन्दो अङ्कुपञ्छन्दोऽक्षरपङ्क्तिषछन्दः पदपङ्क्तिषछन्दो विष्टारपङ्क्तिषछन्दः चूरो भ्राजच्छन्द आच्छन्दः प्रच्छन्दः वशछन्दो परिवशछन्दः शम्भुश्छन्दः परिभुश्छन्दः आच्छन्दो मानश्छन्दो व्याचश्छन्दः सिन्धुश्छन्दः समुद्रश्छन्दः शरीरच्छन्दः काकुप्छन्दः स्त्रीकाकुप्छन्दः काव्यच्छन्दो अङ्कुपञ्छन्दोऽक्षरपङ्क्तिषछन्दः पदपङ्क्तिषछन्दो विष्टारपङ्क्तिषछन्दः चूरो भ्राजसछन्द आच्छन्दः प्रच्छन्दः एवशछन्दो परिवशछन्दः शम्भुश्छन्दः परिभुश्छन्दः आच्छन्दो मानश्छन्दो व्याचश्छन्दः सिन्धुश्छन्दः समुद्रश्छन्दः शरीरच्छन्दः काकुप्छन्दः स्त्रीकाकुप्छन्दः काव्यच्छन्दो अङ्कुपञ्छन्दोऽक्षरपङ्क्तिषछन्दः पदपङ्क्तिश्छन्दो विष्टारपङ्क्तिश्छन्दः क्षूरो भ्राजसछन्द आच्छन्दः प्रच्छन्दः एवच्छन्दो परिवच्छन्दः शम्भुश्छन्दः परिभुश्छन्दः छन्द आच्छन्दो मानश्छन्दो व्याचसछन्दः सिन्धुश्छन्दः समुद्रश्छन्दः शरीरच्छन्दः काकुप्छन्दः स्त्रीकाकुप्छन्दः काव्यच्छन्दो अङ्कुपञ्छन्दो क्षरपङ्क्तिश्छन्दः पदपङ्क्तिश्छन्दो विष्टारपङ्क्तिश्छन्दः क्षूरो भ्राजच्छन्दः आच्छन्दः प्रच्छन्दः एवच्छन्दो परिवच्छन्दः शम्भुश्छन्दः परिभुश्छन्दः आच्छन्दो मानश्छन्दो व्याचश्छन्दः सिन्धुश्छन्दः समुद्रश्छन्दः शरीरच्छन्दः काकुप्छन्दः स्त्रीकाकुप्छन्दः काव्यच्छन्दो अङ्कुपञ्छन्दो क्षरपङ्क्तिश्छन्दः पदपङ्क्तिश्छन्दो विष्टारपङ्क्तिश्छन्दः क्षुरो भ्राजश्छन्दः आच्छन्दः
प्रचच्छन्दः एव छन्दो परिवच्छन्दः सम्भूच्छन्दः परिभूच्छन्द आच्छन्दो मनश्छन्दो व्यजच्छन्दः सिन्धुच्छन्दः समुद्रच्छन्दः शरीरञ्छन्दः ककुप्छन्दः श्रीककुप्छन्दः काव्यञ्छन्दो अङ्कुपञ्छन्दो चरपङ्क्तिच्छन्दः पदपङ्क्तिच्छन्दो विष्टारपङ्क्तिच्छन्दः क्षुरव्रजच्छन्दः आच्छन्दः प्रचच्छन्दः एव छन्दो परिवच्छन्दः छन्दः परिभूषन्दः आच्छन्दो मनश्छन्दो व्यजच्छन्दः सिन्धुच्छन्दः समुद्रच्छन्दः शरीरञ्छन्दः ककुप्छन्दः स्त्रीककुप्छन्दः काव्यञ्छन्दो अङ्कुपञ्छन्दो चरपङ्क्तिच्छन्दः पदपङ्क्तिच्छन्दो विष्टारपङ्क्तिच्छन्दः क्षुरव्रजच्छन्दः आच्छन्दः प्रच्छन्दः एव छन्दो परिवच्छन्दः सम्भ्रूच्छन्दः परिभूच्छन्दः आच्छन्दो मनश्छन्दो व्यजच्छन्दः सिन्धुच्छन्दः समुद्रच्छन्दः शरीरञ्छन्दः ककुप्छन्दः स्त्रीककुप्छन्दः काव्यञ्छन्दो अङ्कुपञ्छन्दो क्षरपङ्क्तिच्छन्दः पदपङ्क्तिच्छन्दो विष्टारपङ्क्तिच्छन्दः रपङ्क्तिच्छन्दः क्षुरव्रजच्छन्दः आच्छन्दः प्रचच्छन्दः एव छन्दो परिवच्छन्दः सम्भ्रूच्छन्दः परिभूच्छन्दः आच्छन्दो मनश्छन्दो व्यजच्छन्दः सिन्धुच्छन्दः समुद्रच्छन्दः शरीरञ्छन्दः ककुप्छन्दः स्त्रीककुप्छन्दः काव्यञ्छन्दो अङ्कुपञ्छन्दो क्षरपङ्क्तिच्छन्दः पदपङ्क्तिच्छन्दो विष्टारपङ्क्तिच्छन्दः क्षुरव्रजच्छन्दः आच्छन्दः प्रच्छन्दः एव छन्दो परिवच्छन्दः शम्भुच्छन्दः परिभूच्छन्दः आच्छन्दो मनश्छन्दो व्यजच्छन्दः सिन्धुच्छन्दः समुद्रच्छन्दः शरीरञ्छन्दः ककुप्छन्दः स्त्रीककुप्छन्दः काव्यञ्छन्दो अङ्कुपञ्छन्दो क्षरपङ्क्तिच्छन्दः पदपङ्क्तिच्छन्दो विष्टारपङ्क्तिच्छन्दः क्षुरव्रजच्छन्दः आच्छन्दः प्रच्छन्दः संयच्छन्दो वियच्छन्दो बृहच्छन्दो रथान्तरच्छन्दो निकायश्छन्दो विवादश्छन्दो गिरशछन्दो व्राजशछन्दः षड्गुष्टुप्छन्दो नुष्टुप्छन्द एव छन्दो परिवच्छन्दो वायसछन्दो वायसकृच्छन्दो विखपर्धाश्छन्दो विशालच्छन्दश्छादिश्छन्दो दूरोहाराच्छन्दस्तन्द्रन् छन्दो अङ्काङ्कन्छन्दः रश्मिना सत्याय त्यहाँ विखपर्धा भने विखपर्धा हो है ख होइन प हो दुईटा पुस्तकमा छ मेरो यसमा के छ विखपर्धा छ कि विखपर्धा छ
पर्दा विखपर्धा हुन्छ प हुन्छ गर त्यहाँ दुईटामा यसमा झन् विखवर्धा लेखेको छ है आच्छन्दः प्रच्छन्दः सञ्जत त्यो पनि ज हो यो संज्ञ लेखेको छ सञ्ज यो काटेर सञ्जच्छन्दो वियच्छन्दो बृहच्छन्दो रथन्तरच्छन्दो निकायशछन्दो विवाधशछन्दो गिरशछन्दो भ्राजशछन्दः सग्गुषतुप्छन्दो नुष्टुप्छन्द एवशछन्दो वारिवशछन्दो वायसछन्दो वायसकृच्छन्दो विखपर्धाश्छन्दो विखप खलाई व लेखेको छ वलाई प बनाइदियो विखपर्धाश्छन्दो विशालच्छन्दश्छादिश्छन्दो दूरोहारच्छन्दस्तन्द्रन् छन्दो अङ्काङ्कश्छन्दः रश्मिना सत्याय अङ्काङ्कश्छन्द है भयो ल दिपेश ल है फेरि अब तिमीहरू सँगसँगै बनाऊ त आच्छन्दः प्रच्छन्दः सञ्जच्छन्दो वियच्छन्दो बृहच्छन्दो रथन्तरच्छन्दो निकायश्छन्दो विवाधशछन्दो गिरशछन्दो भ्राजशछन्दः सग्गुषतुप्छन्दो नुष्टुप्छन्द एवशछन्दो वारिवशछन्दो वायसछन्दो वायसकृच्छन्दो विखपर्धाश्छन्दो विशालच्छन्दश्छादिशछन्दो दूरोहारच्छन्दस्तन्द्रन् छन्दो अङ्काङ्कश्छन्दः कन्छ कि कस अङ्काङ्कन्छन्दः अङ्का अङ्काङ्कन्छन्दः आच्छन्दः प्रच्छन्दः सञ्जच्छन्दो वियच्छन्दो बृहच्छन्दो रथन्तरच्छन्दो निकायश्छन्दो विवाधश्छन्दो गिरश्छन्दो भ्राजश्छन्दः सग्गुस्तुप्छन्दो नुष्टुप्छन्द एवश्छन्दो वारिवश्छन्दो वायश्छन्दो वायसकृच्छन्दो विखपर्धाश्छन्दो विशालच्छन्दश्छादिशछन्दो दूरोहारच्छन्दस्तन्द्रन् छन्दो अङ्काङ्कन्छन्दः रश्मिना सत्याय ल भन त आच्छन्दः प्रच्छन्दः सञ्जच्छन्दो वियच्छन्दो बृहच्छन्दो रथन्तरच्छन्दो निकायश्छन्दो विवाधश्छन्दो गिरश्छन्दो भ्राजश्छन्दः
सग्गुसतुप् छन्दो नुष्टुप् छन्द एवश्छन्दो वारिवश्छन्दो वायश्छन्दो वायस्कृच्छन्दो विखपर्धाश्छन्दो विशालन् छन्दश्छादिश्छन्दो दूरोहारन् छन्दस्तन्द्रन् छन्दो कन् छन्दः रश्मीना सतियाय आच्छन्दः प्रच्छन्दः सञ्जच्छन्दो वियच्छन्दो बृहच्छन्दो रथन्तरञ्छन्दो निकायश्छन्दो विवाधश्छन्दो गिरश्छन्दो भ्राजश्छन्दः सग्गुसतुप् छन्दो नुष्टुप् छन्द एवश्छन्दो वारिवश्छन्दो वायश्छन्दो वायसकृच्छन्दो विखपर्धाश्छन्दो विशालन् छन्दश्छादिश्छन्दो दूरोहारन् छन्दस्तन्द्रन् छन्दो अङ्काङ्कन् छन्दः रश्मीना सतियाय आच्छन्दः प्रच्छन्दः सञ्जच्छन्दो वियच्छन्दो बृहच्छन्दो रथन्तरञ्छन्दो निकायश्छन्दो विवाधश्छन्दो गिरश्छन्दो भ्राजश्छन्दः सग्गुसतुप् छन्दो नुष्टुप् छन्द एवश्छन्दो वारिवश्छन्दो वायश्छन्दो वायस्कृच्छन्दो विखपर्धाश्छन्दो विशालन् छन्दश्छादिश्छन्दो दूरोहारन् छन्दस्तन्द्रन् छन्दो अङ्काङ्कन् छन्दः रश्मीना सतियाय आच्छन्दः प्रच्छन्दः सञ्जच्छन्दो वियच्छन्दो बृहच्छन्दो रथन्तरञ्छन्दो निकायश्छन्दो विवाधश्छन्दो गिरश्छन्दो भ्राजश्छन्दः सग्गुस्तुप् छन्दो नुष्टुप् छन्द एवश्छन्दो वारिवश्छन्दो वायश्छन्दो वायस्कृच्छन्दो विखपर्धाश्छन्दो विशालन् छन्दश्छादिश्छन्दो दूरोहारन् तन्द्रन् छन्दो अङ्काङ्कन् छन्दः रश्मीना सतियाय आच्छन्दः प्रच्छन्दः सञ्जच्छन्दो वियच्छन्दो बृहच्छन्दो रथन्तरञ्छन्दो निकायश्छन्दो विवधश्छन्दो गिरश्छन्दो राजश्छन्दः सग्गुसतुप् छन्दो नुष्टुप् छन्द एवश्छन्दो वारिवश्छन्दो वायश्छन्दो वायस्कृच्छन्दो विखपर्धाश्छन्दो विशालन् छन्दश्छादिश्छन्दो दूरोहारन् छन्दस्तन्द्रन्
छन्दो अङ्काङ्कं छन्दः रसमीनास्त्याय आचच्छन्दः प्रचच्छन्दः सञ्जच्छन्दो वियच्छन्दो बृहच्छन्दो रथं तरं छन्दो निकायश्छन्दो विवादश्छन्दो गिरश्छन्दो राजश्छन्दः सद्गुस्तुप्छन्दो नुष्टुप्छन्द एव छन्दो वरिवश्छन्दो वयश्छन्दो वयस्कृच्छन्दो विकपर्धाश्छन्दो विशालं छन्दश्छदिश्छन्दो दूरो रोहाणं छन्दस्तन्द्रं छन्दो अङ्काङ्कं छन्दः रश्मीनास्त्याय आच्छन्दः प्रच्छन्दः सञ्जच्छन्दो वियच्छन्दो बृहच्छन्दो रथन्तरं छन्दो निकायश्छन्दो विवादश्छन्दो गिरश्छन्दो राजश्छन्दः सद्गुस्तुप्छन्दो नुष्टुप्छन्द एव छन्दो वरिवश्छन्दो वयश्छन्दो वयस्कृच्छन्दो छन्दो विशालं छन्दश्छदिश्छन्दो दूरो दूरो हाडं छन्दस्तन्द्रं छन्दो अङ्काङ्कं छन्दः रश्मीनास्त्याय आच्छन्दः प्रच्छन्दः सञ्जच्छन्दो वियच्छन्दो बृहच्छन्दो रथन्तरं छन्दो निकायश्छन्दो विवादश्छन्दो गिरश्छन्दो व्रजश्छन्दः सद्गुस्तुप्छन्दो नुष्टुप्छन्द एव छन्दो वरिवश्छन्दो वयश्छन्दो वयस्कृच्छन्दो विकपर्धाश्छन्दो विशालं छन्दश्छदिश्छन्दो दूरो हाडं छन्दस्तन्द्रं छन्दो अङ्काङ्कं छन्दः रश्मीनास्त्याय आच्छन्दः प्रच्छन्दः सञ्जच्छन्दो वियच्छन्दो बृहच्छन्दो रथन्तरं छन्दो निकायश्छन्दो विवादश्छन्दो गिरश्छन्दो व्रजश्छन्दः सद्गुस्तुप्छन्दो नुष्टुप्छन्द एव छन्दो वरिवश्छन्दो वयश्छन्दो वयस्कृच्छन्दो विकपर्धाश्छन्दो विशालं छन्दश्छदिश्छन्दो दूरो हरं छन्दस्तन्द्रं छन्दो अङ्काङ्कं छन्दः हरि ॐ रश्मीनास्त्याय यदक्षरं पदभ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः।